इति। तर्हि प्रकर्षेण नूयते स्तूयते परमात्मा अनेन इति प्रणवः। अर्थात परमात्मा येन प्रकर्षेण स्तुतो भवति सः प्रणवः। अर्थात अपरं यत्किमपि भवेत् तत्सर्वमपि ब्रह्मणः निर्देशं परोक्षरीत्या कुर्यात्, परन्तु प्रणवः साक्षात् परब्रह्म वाचकः इति। अतएव वदति ओमित्येकाक्षरं ब्रह्म ओमित्येव व्याहरथ अन्यां वाचं विमुञ्चथ इति। अर्थात यः कश्चन कैवल्यं प्राप्तुमिच्छति, मनसः परिपूर्णां स्थितिं प्राप्तुमिच्छति, तेन प्रणवः एकः ग्राह्यः, अन्या वाक् त्यक्तव्या इति योगसम्प्रदाये एवं वर्तते। तर्हि सः प्रणवः ईश्वरस्य वाचकः। तर्हि अयं सम्बन्धः कस्मात् निष्पन्नः, कदा प्रवृत्तः? वस्तुतः अयम् अनादिः सम्बन्धः। शब्दार्थयोः यथा अनादिः सम्बन्धो भवति तथा अत्रापि अनादिः कश्चन सम्बन्धः इति। नित्ये शब्दार्थसम्बन्धे इति। अर्थात् शब्दः नित्यः, अर्थः नित्यः, तयोः सम्बन्धश्च नित्यः इति व्याकरणशास्त्रे प्रतिपाद्यते। तथा अत्रापि पूर्णरूपेण ओङ्कारः नित्यः, ईश्वरः नित्यः, तयोः द्वयोः सम्बन्धोऽपि नित्यः इति। अतः अत्र कस्मात् कालात् अयं सम्बन्धः प्रवृत्तः इति तु ज्ञातुं न शक्यते इति। एवं तस्य वाचकः प्रणवः इति सूत्रेण उक्त्वा किं करणीयं? प्रणवस्य जपः करणीयो वा? केन रूपेण करणीयम् इति शङ्कायां पुनः अनेन सूत्रेण कथ्यते तज्जपस्तदर्थभावनम्, तज्जपः तदर्थभावनम् इति। अस्माभिः किं करणीयं? तज्जपः करणीयः। अर्थात् तज्जपः, तस्य जपः, तस्य कस्य? प्रणवस्य। प्रणवस्य जपः करणीयः। तदर्थभावनं, प्रणवस्य यः अर्थः भवति तस्य अर्थस्य भावनं करणीयं, मनसि पुनः पुनः भावनं करणीयम् इति। तर्हि एवं ध्याने उपविश्य ओङ्कारः आरब्धव्यः, तेन सह ईश्वरस्य भावना करणीया इति। बहिः प्रणवोच्चारणम्, अन्तः ईश्वरस्य भावना इति द्वयमपि अस्माभिः चित्तवृत्तिनिरोधार्थं करणीयम्, आश्रयणीयम् इति अनेन सूत्रेण कथितं। ततः किं भवति? इदानीम् अग्रिमसूत्रेण कथ्यते प्रणवजपेन, प्रणवार्थस्य ईश्वरस्य भावनेन च किं भवति? उच्यते ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च, ततः प्रत्यक्चेतनाधिगमः अपि अन्तरायाभावश्च इति सूत्रम्। ततः अर्थात् तस्मात्, तस्मात् नाम प्रणवजपात्, ईश्वरभावनात्। तस्मात् किं भवति? तत् यदा परिपक्वं भवति तदा प्रत्यक्चेतनाधिगमः, प्रत्यक्चेतन अधिगमः, प्रत्यक्चेतनं तस्य अधिगमः प्रत्यक्चेतनाधिगमः इति। अधिगमः नाम प्राप्तिः। तर्हि प्रत्यक्चेतनस्य प्राप्तिर्भवति इति एकं फलं। प्रत्यक्चेतनं नाम प्रत्यक्चेतना तावत् जीवः। अतः जीवस्य ज्ञानं भवति, जीवस्य प्राप्तिर्भवति, जीवस्य यथार्थस्वरूपस्य अवगमनं भवति इति एकं फलं। पुनः किं भवति? अन्तरायाभावश्च, अन्तरायाणां विघ्नानाम् अभावोऽपि भवति। अर्थात् अस्माकं योगाभ्यासे ये केचन विघ्नाः भवन्ति, ये केचन अन्तरायाः भवन्ति, ते अन्तरायाः दूरीकृताः भवन्ति एतस्मात् प्रणवजपात् इति। अतः प्रणवजपस्य द्विविधं फलं, जीवस्य स्वरूपज्ञानं, पुनः तन्मार्गे उत्पद्यमानानां विघ्नानां दूरीकरणम् इति। उभयविधमपि फलम् एव एतेन प्रणवजपेन भवति इति। ततः प्रत्यक्चेतनाधिगमः अपि अन्तरायाभावश्च इति। तर्हि इदानीं पुनः जिज्ञासा भवति,
अन्तरायाः के कति, येभ्यः अन्तरायेभ्यः वयं श्रेयसः दूरम् उत्पात्यामहे, तत्र एवं दर्श्यते अन्तरायाः प्रमुखरूपेण 9। अतः उच्यते व्याधि स्त्यान संशय प्रमाद आलस्य अविरति भ्रान्तिदर्शन अलब्धिभूमिकत्व अनवस्थितत्वानि चित्तविक्षेपाः ते अन्तरायाः। 9 अनेन सूत्रेण कथिताः। वयम् एकैकं पश्यामः। वस्तुतः चित्तस्य एते विक्षेपाः भवन्ति, अन्यथा चित्तस्य विक्षेपकारणानि भवन्ति। अतः एते योगस्य अन्तरायाः इति प्रसिद्धाः। के ते? तत्र प्रथमं तावत् व्याधिः इति एकः अन्तरायः। व्याधिः नाम रोगः। वस्तुतः तल्लक्षणं किं? व्याधिः नाम धातुकरणवैषम्यं व्याधिः इति। धातूनां विषमता असमता, करणानां विषमता असमता, स एव व्याधिः इति। धातूनां नाम अस्माकं शरीरे वातपित्तकफ इति 3 धातवः भवन्ति। यत्र धातुसाम्यं भवति तत्र स्वास्थ्यं भवति। अन्यथा धातुवैषम्ये, अर्थात् यदा एकः धातुः प्रकोपितः, यथा वातस्य प्रकोपः अभवत्, किं वा कफस्य प्रकोपः अभवत्, पित्तस्य प्रकोपः अभवत्, तर्हि तेन कारणेन रोगः भवति, विषमता भवति शरीरे। अतः व्याधिरिति वस्तुतः धातुवैषम्यं, क्वचित् करणवैषम्यमपि, अर्थात् एकैकस्य इन्द्रियस्य विषमता असामर्थ्यं भवति चेदपि सोपि व्याधिर्भवति। अतः व्याधिः इति एकः अन्तरायः, सः भवति चेत् वयं योगस्य फलं प्राप्तुं न शक्नुमः इति। अतः व्याधिः प्रथमः अन्तरायः। स्त्यानम् इति वस्तुतः चौर्यं। स्त्यानं नाम वस्तुतः मनः अपहृतमिव, चोरितमिव, तत्र विषयं न गच्छति, तर्हि तत्र स्त्यानमिति एकः अन्तरायः। मनः एकत्र अवधानम् अकृत्वा अन्यत्र गच्छति, तर्हि तत्र तत्फलं न लभ्यते। यथा योगानुष्ठानार्थम् एकः उपविष्टः मनः तत्र स्थापयितुम् इच्छति, परन्तु मनः मुषितमिव चोरितमिव अन्यत्र गच्छति, मनः तत्र न भवति, तर्हि सः तत्फलं प्राप्तुं न शक्नुयात्। अतः स्त्यानम् इति एकः अन्तरायः। व्याधि स्त्यान संशय इति तृतीयः अन्तरायः। संशयः नाम उभयकोटिपरिस्पर्शि ज्ञानम् इति। कथं? यत्र स्थाणुर्वा पुरुषो वा इति ज्ञानं भवति, वस्तुतः सः संशयः, अयथार्थः। संशये तावत् उभयकोटिस्पर्शो भवति। स्थाणुः भवेत्, पुरुषः अपि भवेत् इति उभयत्रापि भवति, अथवा स्थाणुर्भवेद्वा पुरुषः भवेद्वा इत्यपि भवति। तर्हि एकत्र निश्चयः न भवति इति कारणेन सः संशयः प्रमाणं भवितुं नार्हति। संशयः यदि योगविषये भवेत्, तर्हि योगस्य फलं वयं प्राप्तुं न शक्नुमः। कथम्? अयं योगः मह्यम् एतत् फलं दातुं समर्थो वा? अहम् इदानीम् एतस्य योगाभ्यासस्य फलं प्राप्तुं शक्नुयां वा इति यदि सन्देहो भवेत्, संशयो भवेत्, तर्हि तत् फलं तदा न प्राप्येत। अतः मनसि संशयः इत्यपि एकः अन्तरायः। तथा प्रमादः इति। प्रमादः नाम अनवधानता। यदि अस्माकं पूर्णम् अवधानं तत्र न भवति, तर्हि अनवधानस्य कारणेन वयं योगफलेन वञ्चिताः भवेम। तेन प्रमादः अपि एकः अन्तरायः भवति। यथा वयं योगानुष्ठानार्थम् उपविष्टाः, परन्तु अनवधानवशात् एकधा करणीयं चेत् वयम् अन्यथा कृतवन्तः, तर्हि तस्य दुष्परिणामः भवेत्। यथा वदन्ति अगस्त्यसंहितायाम् इतरत्र च, यदि प्राणायामः विधिवत् न कृतः चेत् तस्य प्राणायामस्य दुष्परिणामः भवति इति। अतः ग्रीष्मकाले यदा सूर्यनाडीद्वारा
स्पन्दः कृतः, प्राणायामः कृतः, तर्हि सूर्यनाडी चोदिता भवति इति कारणेन तत्र उष्णं वर्धेत, तथा चन्द्रनाडीद्वारापि शैत्यकाले। अतः कालानुसारं कीदृशः प्राणायामः करणीयः इति सावधानमनसा यदि वयं न कुर्याम तर्हि तत्र प्राणायामस्य योग्यं फलम् अप्राप्य वयं दुष्परिणामं प्राप्नुमः इति। तेन कारणेन प्रमादः इत्यपि एकः अन्तरायः अस्माभिः सम्यक् दूरीकर्तव्यः, अस्माभिः तत्र अवधानं दर्शनीयम् इति। व्याधि, स्त्यान, संशय, प्रमाद इति तदनन्तरम् आलस्यम् इति। आलस्यम् अर्थात् अलसत्वम्, अर्थात् तत्र आनन्द अभावः। यत्र आनन्दः अनुभवितव्यः तत्र तस्य अभावो भवति। यथा शरीरस्य गुरुत्वकारणेन आलस्यं भवेत्, मनसः गुरुत्वकारणेनापि आलस्यं भवेत्। तर्हि शरीरं यदा गुरु भवति तर्हि तस्य भारकारणेन आलस्यं भवति। प्रातःकाले शीघ्रम् उत्थातुं मनो न भवति, प्रातःकाले शीघ्रम् उत्थातुम् इच्छामः चेदपि शरीरं न सहकरोति। अनया रीत्या शारीरिकगुरुत्वकारणेन अस्माकम् आलस्यं भवति। तेन कारणेन अस्माकं योगाभ्यासे प्रगतिर्न भवति। तर्हि किं करणीयं? शारीरिकगुरुत्वस्य परिहारः करणीयः। आसनानाम् अनुष्ठानेन, प्राणायामस्य अनुष्ठाने च अस्माभिः शनैः शनैः शारीरिकं गुरुत्वं न्यूनीकर्तव्यं, शरीरं योगानुभवस्य कृते समर्थं करणीयं। तथा मनसः गुरुत्वमपि भवति। यदा मनः गुरु भवति तत्र तमोगुणस्य आधिक्यं भवति, तमोगुणः अधिकः भवति, तर्हि अस्माकं मनः तस्मिन् विषये न प्रवर्तते। तर्हि वयं तत्र तत् फलमपि प्राप्तुं न शक्नुमः इति आलस्यम् इति वस्तुतः महान् कश्चन प्रत्यवायः अस्मिन् योगानुष्ठाने। व्याधि, स्त्यान, संशय, प्रमाद, आलस्य इति अन्तरायानन्तरं पुनः अविरतिः इति एकः अन्तरायः। अविरतिः नाम वैराग्यस्य अभावः इति। यदा वैराग्यं न भवति, पूर्णरूपेण प्रतिष्ठितम् अस्माकं मनसि, तर्हि अस्माकं मनः पुनः पुनः विषयेषु गच्छति, विषयान् प्रति धावति। तेन कारणेन अस्माकं पुनः पुनः तत्र आसक्तिर्भवति। तस्मात् कारणात् पुनः अस्माकं योगानुष्ठाने सामर्थ्यं न भवति, योगफलं न लभ्यते इति अविरतिः इत्यपि एकं महत् कारणं योगानुभवस्य अभावे। तर्हि वदति अविरतिः अर्थात् यावत्पर्यन्तं मनसि आसक्तिर्भवेत् तावत्पर्यन्तं योगफलं न प्राप्येत इति। अविरतिः। पुनः भ्रान्तिदर्शनम् इति, अर्थात् भ्रमः। यदा भ्रान्तिदर्शनं भवति, अर्थात् वस्तुतः योगानुष्ठानसमये निद्रा प्राप्ता, परन्तु यदि साधकः चिन्तयेत् मया योगनिद्रा प्राप्ता इति, यदि सः साधारणनिद्रायाः योगनिद्रायाश्च अन्तरं न जानीयात् तर्हि तत्रैव भ्रान्तः सः तत्रैव भवेत्। तथैव एकम् अनुभवं प्राप्य सः अयमेव महान् योगानुभवः इति मत्वा भ्रान्त्या तत्रैव तिष्ठति चेत् अहं परिपूर्णः, अहं कृतकृत्यः इति यदि भावयेत् तर्हि सः अग्रे योगानुभवे प्रगतिं न प्राप्नुयात्। एवं भ्रान्तिदर्शनम् इत्यपि एकं कारणं भवति। अतः अन्तरायः इति तस्य नाम। पुनः भ्रमः निवारितश्चेदपि क्वचित् एवं भवेत् यत् अलब्धभूमिकत्वम् इति। अलब्धभूमिकत्वम् अर्थात् योगदर्शने याः याः भूमयः कथिताः ताः भूमयः क्रमेण प्राप्तव्याः वस्तुतः, परन्तु एकां योगभूमिं प्राप्य पुनः तदुत्तरां भूमिं न प्राप्नोति। तत्रैव एकस्यामेव अवस्थायाम् अधिककालं यावत् भवति, तर्हि वस्तुतः सः अन्तरायः अलब्धभूमिकत्वनामकः। अतः अस्माभिः एतत् ज्ञातव्यं गुरुमुखात् यत् वयं सद्यः कस्याम् अवस्थायां स्मः, इतः परं का अवस्था भवति, कथं सा अवस्था प्राप्तव्या, तदर्थं मया कानि साधनानि अनुष्ठेयानि इति अस्माभिः ज्ञातव्यं भवति आचार्यात्।
अतः अत्र वदति अन्तरायेषु अलब्धभूमिकत्वम्। अस्तु, काचन भूमिः प्राप्ता, काचन भूमिः अधिगता, काचन योगावस्था प्राप्ता, अस्तु, परन्तु तस्याम् अवस्थायां यदि वयं सम्यक् स्थातुं न शक्नुमः, अधिककालं यावत् भवितुं न शक्नुमः, तर्हि अनवस्थितत्वम् इति अन्तरायः। अर्थात् योगभूमिः प्राप्तुमेव अशक्या, कथञ्चिदपि सा प्राप्ता चेदपि तत्र अधिककालं यावत् स्थितिरेव अशक्या। अतः अन्तरायः इति अप्राप्तिरपि भवति, अस्थितिरपि भवति। अतः अत्र उच्यते अनवस्थितत्वं, नाम प्राप्तायाम् अवस्थायाम् अधिककालं यावत् अस्थितिः, स्थितेः अभावः इति एकः अन्तरायः। एवम् आहत्य 9 अन्तरायाः अनेन सूत्रेण कथिताः। एते चित्तविक्षेपाः। एतेषामेव अन्तरायाणां नामान्तरं विद्यते चित्तविक्षेपाः इति। अर्थात् यैः चित्तं बहुषु विषयेषु विक्षिप्यते, बहुषु विषयेषु धावति, ते विक्षेपाः इति, त एव अन्तरायाः इति। एतेषामेव अपरमपि नाम विद्यते चित्तमलाः इति, अथवा योगदोषाः इति। तर्हि एते 9 भवन्ति। परन्तु एतैः सह इतोपि भवन्ति यत् दुःख दौर्मनस्य अङ्गमेजयत्व श्वासप्रश्वासाः विक्षेपसहभुवः इति सूत्रम्। दुःख दौर्मनस्य अङ्गमेजयत्व श्वासप्रश्वासाः विक्षेपसहभुवः इति। विक्षेपसहभुवः, विक्षेपेण सह भवन्ति इति विक्षेपसहभुवः। अर्थात् ये विक्षेपाः पूर्वसूत्रेण कथिताः, तैः विक्षेपैः सह एतेपि 5 भवन्ति। ते के? दुःखं, दौर्मनस्यम्, अङ्गमेजयत्वं, श्वासः प्रश्वासः इति 5। दुःखम् इति, दुःखमिति किं? वस्तुतः इन्द्रियेभ्यः यत् प्रतिकूलम्, इन्द्रियेभ्यः यत् अरुचितं तद् दुःखं भवति। दुःखं नाम वस्तुतः इन्द्रियस्य तद्विषय अप्राप्तिकारणेन या प्रतिकूला भावना भवति सा दुःखमिति। एतत् त्रिविधं भवति: आधिदैविकम्, आधिभौतिकम्, आध्यात्मिकम् इति। अत एव सांख्यकारिकायाः आरम्भे उक्तं दुःखत्रयाभिघातात् जिज्ञासा तदपघातके हेतौ दृष्टे सापार्था चेत् न एकान्तात्यन्ततो भावात् इति। एवं दर्श्यते यत् वस्तुतः यः कश्चन आध्यात्मिकं मार्गं प्रविशति, तत्र प्रवृत्तो भवति, तस्य कारणं दुःखत्रयाभिघातात्। सर्वोपि दुःखत्रयस्य अभिघातेन, अर्थात् दुःखत्रयं प्राप्य तद् दुःखत्रयं परिहर्तुम् इच्छया तं मार्गम् अनुसरति। तर्हि दुःखत्रयाभिघातात् जिज्ञासा भवति तद् अपघातके हेतौ। अर्थात् कस्मात् एतद् दुःखत्रयं दूरी भवेत् इति सः चिन्तयति। तर्हि तद् अपघातके हेतौ तस्य जिज्ञासा भवति इति तत्र दर्शितम्। एतत् त्रयं किम्? आध्यात्मिकम्, आधिभौतिकम्, आधिदैविकम् इति। अर्थात् शरीरस्य कारणेन, मनसः कारणेन जायमानं दुःखम् आध्यात्मिकम्, भूतानां कारणेन जायमानं दुःखम् आधिभौतिकम्, पुनः तदुपरि दैवकारणेन यत् जायते तस्य दुःखस्य नाम आधिदैविकम् इति। वस्तुतः एतत् त्रिविधमपि दुःखं परिहर्तुं शक्यम् इति शास्त्रे प्रतिपाद्यते। तदग्रे वयं द्रक्ष्यामः। अत्र दुःखमिति विक्षेपेण सह भवति। अर्थात् यत्र एते चित्तविक्षेपाः नव भवन्ति, तैः साकं दुःखं भवति। दुःखमेव न, दौर्मनस्यं भवति। दौर्मनस्यं नाम वस्तुतः अस्माकं दुर्मनस्ता, अर्थात् अस्माकं मनः तत्र न भवति, तद् वस्तुतः पूर्णरूपेण असमर्थं भवति। अतः दौर्मनस्यमिति चित्तविक्षेपजनितं। पुनः किं भवति? अङ्गमे जयत्वं, शरीरे कम्पः भवति, वेपथुः भवति।
यदि कम्पः भवति शरीरे तर्हि कम्पस्य कारणेन अस्माकं शरीरं न सहकरोति, तेन कारणेन मनः योगानुभवं न प्राप्नोति। अतः अङ्गमे जयत्वमपि विक्षेपसहभूः अन्तरायः। पुनः किं भवति? श्वासः प्रश्वासः इति। श्वासः नाम बहिस्तनवायोः अन्तः आकर्षणं नासापुटद्वारा। यदि श्वासः भवति पुनः प्रश्वासः भवति, तेन कारणेन मनः बहिर्मुखं भवति। अत एव तत्र योगवासिष्ठे योग उपनिषत्सु एतदेव सूचितं यत् वायुः प्राणस्पन्दः इति द्वयमपि परस्पराश्रितं। यदा अस्माकं प्राणवायुस्पन्दनं भवति तेन कारणेन मनसः स्पन्दनं भवति, यत्र मनसः स्पन्दनं भवति तत्र प्राणवायुस्पन्दनं भवति इति अनया रीत्या द्वयोः मध्ये कश्चन घनिष्ठः कश्चन सम्बन्धः वर्तते इति। अतः श्वासप्रश्वासाः इति एते सर्वेपि पञ्च मिलित्वा विक्षेपैः सह भवन्ति इति। इदानीम् एतेन सूत्रद्वयेन किं कथितं? वयमेवं पश्यामः, प्रणवस्य जपेन प्रणवार्थस्य च भावनेन अन्तरायाः दूरीभवन्ति। ते अन्तरायाः अत्र चित्तविक्षेपाः भवन्ति नव, तैः सह भवन्ति पञ्च इति आहत्य दूरीभवन्ति यदि वयं प्रणवस्य जपं कुर्मः, ईश्वरस्य ध्यानं कुर्मः इति अत्र प्रतिपादितं वर्तते। तत् प्रतिषेधार्थम् एकतत्वाभ्यासः इति इदानीन्तनं सूत्रं। तत् प्रतिषेधार्थम् एकतत्वाभ्यासः। तत् प्रतिषेधार्थं, तत् इति पूर्वोक्त अन्तरायाणां निर्देशः, तैः सह सम्बन्धः। अतः किं भवति? तत् प्रतिषेधः नाम तेषाम् अन्तरायाणां प्रतिषेधः। तेषाम् अन्तरायाणां प्रतिषेधाय इति तेषाम् अन्तरायाणां प्रतिषेधार्थम्। अतः तत् प्रतिषेधार्थम् इत्यस्य अयमर्थः, तेषाम् अन्तरायाणां प्रतिषेधं कर्तुम् एकतत्वाभ्यासः। एकं तत्वम् एकतत्वं, तस्य अभ्यासः एकतत्व अभ्यासः इति। अर्थात् एकस्यैव तत्वस्य पौनःपुन्येन यदि ध्यानं क्रियते, स्थिति प्राप्तेः कृते प्रयत्नः क्रियते, तर्हि ते सर्वेपि अन्तरायाः दूरङ्गताः भवन्ति इति। तेषाम् अन्तरायाणां यदि प्रतिषेधः करणीयः तर्हि अस्माभिः किं करणीयम्? अस्माभिः एकस्य तत्त्वस्य अनुसन्धानं करणीयं। तदेकं तत्त्वं किं? तदेकं तत्त्वम् ईश्वरतत्त्वमपि भवति, अन्यदपि तत्त्वं भवितुमर्हति। यतः अत्र व्याख्यातृषु मतभेदो दृश्यते। केचन व्याख्यातारः कथयन्ति एकं तत्त्वं नाम वस्तुतः भेदरहितम् एकं तत्त्वं यत्किमपि तत्र मनः निधातव्यम् इति। वाचस्पतिमिश्रानुसारं तत्र ईश्वर एव एकतत्त्वम्, अतः एकतत्वाभ्यासः इत्यस्य अर्थः ईश्वरप्रणिधानमेव इति। अतः वस्तुतः अत्र पूर्वोक्तस्य अभ्यासस्य समाप्तिर्दृश्यते यत् तत्र स्थितौ यत्नः अभ्यासः तदेव अत्रापि कथ्यते यत् तत् प्रतिषेधार्थम् एकतत्वाभ्यासः इति। वस्तुतः ध्याने उपविश्य यदि एकस्य तत्त्वस्य अनुसन्धानं साधकः कुर्यात् तर्हि तस्य व्याधि, स्त्यान, संशय, प्रमादादि अन्तरायाः न भवन्ति। यदि भवन्ति तदापि निवृत्ताः भवन्ति इत्यपि कथ्यते। अतः तत् प्रतिषेधार्थम् एकतत्वाभ्यासः इति। पुनः एवं योगाभ्याससमये अस्माकं मनस्सु यदि विपरीतभावनाः उदिताः भवेयुः, यथा असूया, ईर्ष्या, द्वेषः इत्यादि प्रतिकूलभावनाः यदि उत्पद्येरन् तर्हि अस्माकं योगाभ्यासः तादृशं फलं न यच्छेत्। अतः तासां भावनानां दूरीकरणं केनोपायेन कर्तुं शक्यते इति अत्र प्रतिपाद्यते इदानीं सूत्रेण। मैत्री करुणा मुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनम् इति। मैत्री करुणा मुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातः चित्तप्रसादनम्। चित्तप्रसादनं भवति। किं भवति चित्तप्रसादनं?
मनसः स्थितिनिबन्धनं भवति। तर्हि चित्तप्रसादनम् इत्यस्य अर्थः मनसः प्रसन्नता। मनसः प्रसन्नता कस्मात् हेतोः भवेत् वदति? सुख दुःख पुण्य अपुण्य इति चत्वारः प्रकाराः। तेषु अस्माकं कीदृशी भावना भवेत्? मैत्री करुणा मुदित उपेक्षा इति यथाक्रमं भावना कर्तव्या। तर्हि इदानीं वयं पश्यामः, यथा कश्चन सुखितः, सुखमस्य जातम्, अतः सुखिते तस्मिन् अस्माभिः का भावना दर्शनीया वदति? मैत्री। सुखितैः सह सुखिभिः सह सुखयुक्तैः सह मैत्री करणीया, न तु असूया। तेन कारणेन अस्माकं मनः प्रसन्नं भवति इति एकं परिकर्म, एकः उपायः। पुनः कश्चन दुःखी अस्ति, तर्हि दुःखिते तस्मिन् का भावना दर्शनीया वदति? करुणा। सः दुःखी जातः इति अस्माभिः आनन्दः नानुभवनीयः, तत्र करुणा दर्शनीया। यदि स्वयं वयं दुःखम् अनुभवामः तर्हि अस्माकं यादृशी पीडा भवति तादृशी तस्यापि इति मत्वा तत्र करुणा प्रदर्शनीया इति द्वितीया भावना। तथैव यः पुण्यवान् भवति, पुण्यकर्म करोति, तर्हि तस्य पुण्यं दृष्ट्वा ईर्ष्या करणीया वा असूया वा करणीया? तथा नास्ति। तत्र कीदृशी भावना दर्शनीया? मुदित इति भावना दर्शनीया। अर्थात् तस्य पुण्यकर्माणि दृष्ट्वा अस्माभिः आनन्दिभिः भाव्यम्, अर्थात् अस्माभिः आनन्दः प्राप्तव्यः। यत् अस्माभिः यत् करणीयं परन्तु केनापि कारणेन कर्तुम् अशक्यं, तादृशं पुण्यकार्यं सः कश्चन करोति इति आनन्दः अनुभवितव्यः। तस्य पुण्यकर्मणः फलं बहवः प्राप्नुयुः इत्यपि अस्माभिः आनन्दः भोक्तव्यः। एवं पुण्यजनानां विषये मुदित इति भावना कर्तव्या। तथैव अपुण्यजनानां विषये का भावना कर्तव्या? यदि केचन अपुण्यं कार्यं कुर्वन्तः दृश्यन्ते तर्हि तत्र द्वेषः न करणीयः, परन्तु उपेक्षा बुद्धिः दर्शनीया। उपेक्षा बुद्धिर्नाम वस्तुतः अनेन सह मम सम्बन्धो नास्ति, तथापि एषः अपुण्यं कार्यं करोति, पापकार्यं करोति, तर्हि तस्य फलं सः एव अनुभवेत् कालान्तरे इति उपेक्षा बुद्धिः करणीया। यतः वारं वारं यदि वयं तदेव पापकार्यं वयं भावयामः तर्हि पापस्य किञ्चित् फलस्य अर्धभागं वयमपि प्राप्नुयाम इति भयेन अस्माभिः तत्र उपेक्षा बुद्धिः करणीया इति। वस्तुतः अस्माकं मनः प्रसन्नं स्थापयितुं ये केचन उपायाः भवन्ति ते अत्र मैत्री करुणा मुदित उपेक्षा रूपेण कथिताः। एतत् कृत्वा वयं किं प्राप्नुयाम? अत्र चित्तप्रसादनं, चित्तस्य प्रसन्नाम् अवस्थां वयं प्राप्नुमः। यदि चित्तं प्रसन्नम् अग्रे गत्वा किं भवति? यदि चित्तं प्रसन्नं तर्हि तत् श्रद्दधाति, अर्थात् श्रद्धां दर्शयति। यदि श्रद्धां दर्शयेत् अग्रे गत्वा किं कुर्यात्? अग्रे योगस्य फलं समाधिरूपं प्राप्नुयादेव। एवं योगस्य फलं प्राप्तुं योग्यम् अस्माकं मनः भवेत् इति धिया अस्माभिः मैत्री करुणा इत्यादिकं तत्र तत्र दर्शनीयम् इति एकः उपायः अस्मिन् सूत्रे प्रदर्शितः। अयम् एक एव उपायो वा पुनः उपायान्तरं विद्यते वा? अस्ति। मनसः निरोधं कर्तुं, मनसः एकाग्रतां वर्धयितुम् उपायाः सन्ति। कथम् उच्यते सूत्रेण? प्रच्छर्दन विधारणाभ्यां वा प्राणस्य, प्रच्छर्दन विधारणाभ्यां वा प्राणस्य, प्राणस्य प्रच्छर्दन विधारणाभ्याम् इति। प्रच्छर्दनं विधारणम् इति द्वयम्। एताभ्यामपि प्राणस्य चित्तं निरोधः भवति इति। अर्थात् मनसः एतद्वयमपि स्थितिनिबन्धनं भवति इति तात्पर्यं। तत्र प्रच्छर्दनं नाम किं? कौष्ठस्य वायोः बहिः निस्सारणम्। अर्थात् अस्माकं कुक्षिगतवायुः यदा बहिः निस्सार्यते तदा प्रच्छर्दनम् इति भवति, अर्थात् रेचनं। पुनः विधारणं,
अर्थात पुनः वायुम् आकृष्य नासापुटाभ्यां यदि वयं धारयामः तर्हि धारणं भवति। अस्यैव अन्तःकुम्भकमित्यपि नाम। एवं रेचनेन कुम्भकेन च अस्माकं मनः स्थिरं भवति इति अनेन सूत्रेण सूचितं। परन्तु केषाञ्चन व्याख्यातॄणां मतानुसारम् अत्र प्रच्छर्दनम् इति रेचनं, विधारणम् इति बहिः कुम्भकं, न तु अन्तःकुम्भकम् इति। अतः पुनः वायुं समापूर्य तत्र कुम्भकं करणीयम् इति ते न गृह्णन्ति। तदपेक्षया केवलं विधारणम् अर्थात् बहिरेव तथा स्थगनम् इति ते भावयन्ति। अन्येषां मतानुसारं तावत् रेचनं कृत्वा पुनः पूरणं करणीयमिति। अतः प्रच्छर्दनं नाम रेचनं, विधारणं नाम पूरणम् इति केचन गृह्णन्ति। प्रच्छर्दनं नाम रेचनं, विधारणं नाम कुम्भकम् इति अपरे गृह्णन्ति। अनया रीत्या अस्य सूत्रस्य उभयथापि व्याख्यानं दृश्यते। अत्र प्रच्छर्दनविधारणाभ्यां वा प्राणस्य प्रच्छर्दनं, प्राणस्य विधारणम् इति उभयत्रापि प्राणशब्दस्य सम्बन्धः। परन्तु वा इति अस्य शब्दस्य कथम् अन्वयः? वस्तुतः वा इति विकल्पवाचकः अव्ययः। तथापि मैत्र्यादिभिः अत्र विकल्पः न दर्शितः। अत्रैव केवलम् अग्रिमैः उपायैः सह अत्र विकल्पः प्रदर्शितः। अतः मैत्री करुणा मुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातः चित्तप्रसादनम् इति सूत्रेण यत् कथितं तत्तु सर्वथा सर्वदा च आचरणीयमेव, तत्र विकल्पो नास्ति इति अस्माकं योगतात्पर्यं। पुनः इतोपि भवति विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धनी। विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धनी इति। मनसः स्थितिनिबन्धनी अर्थात मनसः स्थितिः यया निबध्यते सा का? वदति विषयवती वा प्रवृत्तिः इति। अर्थात मनसः प्रवृत्तिर्भवतु, परन्तु तादृशी प्रवृत्तिर्भवतु यया प्रवृत्त्या मनः स्थिरं भवेत्। का सा प्रवृत्तिः? वदति विषयवती। परन्तु एषा विषयवती प्रवृत्तिः विलक्षणा। वस्तुतः अस्माकं सर्वत्रापि विषयवती एव प्रवृत्तिर्भवति मनसः। यत्र मनः गच्छति तत्र तं विषयं गृह्णात्येव। अतः मनसः विषयवती प्रवृत्तिर्भवत् एकाग्रता कारणमिति उच्यते। तर्हि वस्तुतः पुनः उपायान्तरं न भवति, तत् विलक्षणम् उपायं तु न भवत्येव। अतः अत्र विषयवती इति शब्दस्य कश्चन विशिष्टः अर्थः भवति। दिव्यविषयवती इति अस्माभिः ज्ञातव्यं। दिव्यविषयवती यदि अस्माकं मनसः प्रवृत्तिर्भवति तर्हि मनः स्थिरं भवति। दिव्यविषयवती नाम यथा दिव्यगन्धस्य ज्ञानं भवति, दिव्यशब्दस्य ज्ञानं भवति, दिव्यस्पर्शस्य ज्ञानं भवति, दिव्यरसस्य ज्ञानं भवति, तथा दिव्यविषयाणां यदि ज्ञानं भवेत् तस्मात् ज्ञानात् मनः स्थिरं भवति। अतः विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धनी इति सूत्रम् अत्र कथितम्। एवमेव इतोपि एकम् उपायं वयं द्रष्टुं शक्नुमः अन्येन सूत्रेण। विशोका वा ज्योतिष्मती। विशोका वा ज्योतिष्मती। पुनः पूर्वसूत्रात् प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी इति योजनीयं। तर्हि यथा तत्र विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धनी इति सूत्रम् अभवत्, तथा अत्रापि विशोका वा ज्योतिष्मती प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धनी इति अनुवृत्तिर्भवति। तर्हि विशोका वा ज्योतिष्मती वृत्तिर्भवति चेत् मनः स्थिरं भवति। यथा ज्योतिष्मती इति अर्थात प्रकाशात्मिका। यदि प्रकाशात्मिका वृत्तिर्भवति तदा सर्वविधः शोकः दूरं गच्छति, नष्टो भवति। तेन कारणेन विशोका शोकरहिता इति तस्याः वृत्तेः नाम। शोकरहिता वृत्तिर्भवतु, अन्यथा तत्र
विषयवती वा प्रवृत्तिर्भवतु, उभयविधापि प्रवृत्तिः ज्योतिष्मती इत्येव। अर्थात् दिव्यविषयस्य प्रवृत्त्या ज्योतिष्मती प्रवृत्तिर्भवति तर्हि मनः स्थिरं भवति। अन्यथा एवं विशोका प्रवृत्तिर्भवति, शोकरहिता आनन्दरूपा यदि प्रवृत्तिर्भवति तर्हि सापि ज्योतिष्मती, यतः प्रकाशात्मिका भवति इति उभयग्रहणमत्र कृतं। यथा ध्यानकाले मनः एकं कमलम् इति भावयित्वा हृदयकमले एवं एकं तत्त्वं प्रतिष्ठाप्य सः पूर्णरूपेण तत्र मनः स्थापयति तर्हि तस्य विशोका अवस्था भवति, सर्वोऽपि शोकः व्यपगच्छति इति। तथा सः आज्ञाचक्रे केवलं प्रकाशमेकं पश्येत्, तत्र ज्योतिष्मती प्रवृत्तिर्भवति, तत्र सः सूर्यं चन्द्रं तारादिकञ्च द्रष्टुं शक्नुयात् तस्मिन् प्रकाशे। तर्हि एतादृशयोगाभ्यासेन ज्योतिष्मती प्रवृत्तिर्भवति, सा प्रवृत्तिः मनः स्थिरं करोति इति। तथा इतोपि एकः उपायः भवति मनसः निग्रहणार्थं, मनसः एकाग्रता सम्पादनार्थं। सः उपायो नाम वीतरागविषयं वा चित्तम् इति। अर्थात् वीतरागविषयं चित्तं, चित्तस्य तद्विशेषणं। वीतः रागः येभ्यः ते वीतरागाः। वीतराग